वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्बोजयोनिरसृजत् किल जीवदेहान् तास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहान् अपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीति अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानदून तेने त्वदीयचरणं स्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमान त्वत्पादभक्तिरसिका जगृहुर्न वाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धदोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेश नामानि ते कुरुपदानि च हाविरिञ्जेति आदौ रुरोद किल तेन सरुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्न प्राह प्रजा विरचनाय च सादरं तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्ग सम्पूर्यमाण भुवन त्रयभीतचेताः मामा प्रजासृज तपश्चरमङ्गलायेति आचष्टतं कमलभूर्भवतीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रि तत्राङ्गिरा क्रतुमुनि पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदास धर्मादिकान् अभिसृजन्नथ कर्दमं च वाणीं विधाय वितिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजै उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्या कुर्वन् निजाननगणचतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजम् आश्रितोऽभूत् जानन्नुपायम् अथ देहम् अजो विभज्य स्त्रीपुंसभावम् अभजत् मनुतत्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान्. श्री गुरुवायूरप्पा शरणम्.